इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ। पहलगाम आतङ्क्याक्रमणस्य प्रथमवर्षस्य अवसरे यूरोपीय संघः भारतेन सह ऐक्यभावं प्रकटितवान्। एकस्मिन् वक्तव्ये यूरोपीय संघः वदति यत् गतवर्षे एप्रिल मासस्य 22 दिनाङ्के आक्रमणे मृतानां 26 पीडितानां स्मरणे भारतस्य जनैः सह अस्ति। यूरोपीय संघः सर्वविध प्रकाराणां भयोत्पादनस्य दृढं निन्दाम् अकरोत्। नवदिल्ल्यां ब्रिटिश उच्चायोगेनापि श्रद्धाञ्जलिः समर्पितं। सहैव शान्तेः सुरक्षायाः च प्रतिबद्धता पुनः दृढीकृतम्। अयम् आक्रमणः जम्मू कश्मीर प्रदेशे अभवत्। पाकिस्तानस्य लश्कर ए तैयबा इत्यनेन संघटनेन कृतः आसीत्, यस्मिन् अधिकांशाः पर्यटकाः मृताः आसन्। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रशासनिक अधिकारिणः विकसित भारतस्य निर्माणलक्ष्येन सह सर्वान् प्रयत्नान् योजयितुम् आहूतम्। देशस्य प्रशासनिक सेवकेभ्यः लिखिते पत्रे श्रीमोदी निरन्तराधिगमे क्षमता निर्माणे च तेषां प्रतिबद्धताम् अङ्गीकृतवान्। सद्यैव समाप्यमाने कर्मयोगी साधन सप्ताहे प्रशासनिक सेवकाः उत्साहपूर्वकं भागग्रहणाय अभिनन्दयन् सः वदति यत् अस्मिन् सप्ताहे अधिगमोत्सवे सम्पूर्णे देशे नागरिक सेवकाः उत्साहेन सह सम्मिलिताः अभवन्। ह्यः प्रशासनेन उक्तं यत् देशे तैलस्य वातेन्धनस्य च अविरामपूर्तिः सुनिश्चीयते। पश्चिमेष्या विवादस्य विषये नवदिल्ल्याम् अन्तर्मन्त्रालयीयं विवरणं सम्बोधयन्ती पेट्रोलियम प्राकृतिक गैस मन्त्रालयस्य संयुक्त सचिवः सुजाता शर्मा इत्येषा अवदत् यत् देशे एलपीजी पीएनजी पेट्रोल डीजल इत्येतेषां सामान्यपूर्तिं सुनिश्चेतुं सर्वविध उपायानि कृतानि सन्ति। सा अवोचत् यत् गृह्य एलपीजी इत्यस्य आपूर्तिः सामान्यः अस्ति, तथा च परह्यः 45 लक्षाधिकानि आरक्षणानि पञ्जीकृतानि, तथा च प्रायः 51 लक्षाणि यावत् गृह्य एलपीजी इत्येतानि वितरितानि। सा अग्रे अवदत् यत् परह्यः 8 सहस्राधिक टन परिमितं यावत् वाणिज्यिक एलपीजी आवंटितानि। उद्योग प्रवर्धन विभागस्य तथा आन्तरिक व्यापार विभागस्य च संयुक्त सचिवः निधि केसरवाणी इत्येषा अवदत् यत् संकोचितस्य प्राकृतिक गैस इत्यस्य तथा जैविक गैस इत्यस्य च अन्तर्गतं वितरण केन्द्राणां कृते अनुज्ञानपत्राणाम् आवंटनं प्रक्रिया त्वरिता कृता अस्ति। तमिलनाडु राज्ये एकचरणीय मतदानस्य कृते पश्चिम बंग प्रदेशे अद्य विधानसभा निर्वाचनस्य प्रथमचरणीय मतदानस्य च कृते सर्वाः व्यवस्थाः कृताः सन्ति। तमिलनाडु राज्ये राज्यस्य सर्वेषु 43,200 निर्वाचनक्षेत्रेषु मतदानं भविष्यति। प्रसारमाध्यमान् सम्बोधयन्ती राज्यस्य मुख्य निर्वाचनाधिकारिणा अर्चना पट्नायक इत्येषा अवदत् यत् राज्ये सर्वत्र स्थापितेषु 64,570,000 मतदानकेन्द्रेषु प्रायः 73,00,000 मतदाराः स्वमतानां प्रयोगं करिष्यति। पश्चिम बंगाल राज्ये प्रथमे चरणे 16 मण्डलानां 52,000+ आसनानि समाविष्टानि सन्ति। राज्ये द्वितीयचरणस्य मतदानम् अस्मिन्नेव मासे 29 दिनाङ्के भविष्यति। उत्तराखण्डे ह्यः प्रातः 8 वैदिक मन्त्रैः पारम्परिकानुष्ठैः च भक्तानां कृते केदारनाथ धाम्नः द्वाराणि उद्घाटितानि। तत्र उपस्थितानां बहुसंख्याकानां भक्तानां मध्ये उत्साहस्य भक्तेः च अद्वितीयः संगमः दृष्टः। अस्मिन् अवसरे उदग्रविमानेन मन्दिरे पुष्पवृष्टिः अभवत्। प्रथमा पूजा प्रधानमन्त्रिणः नरेन्द्र मोदिनः कृते आसीत्। मुख्यमन्त्री पुष्कर सिंह धामी अपि अस्मिन् अवसरे उपस्थितः आसीत्। भारतीय ऋतुविज्ञान विभागेन आगामी दिनद्वयोः राष्ट्रिय राजधानी प्रदेशे उष्णलहर्याः कृते प्रति
पीतवर्णस्य सञ्चेतना प्रसारिता अस्ति। विभागेन पूर्वानुमितं कृतं यत् आगामि दिनद्वयोः हरियाणा चण्डीगढे पञ्जाब उत्तरप्रदेश मध्यप्रदेश छत्तीसगढ़ राज्येषु च उष्णतरंग प्रवर्तयिष्यते। तथैव ओडिशा राजस्थान पश्चिमबंग राज्येषु च एतादृशी स्थितिः अपेक्षते। पर्यावरण रक्षणस्य समर्थनार्थं ह्यः सम्पूर्णे विश्वे भूदिवसः आचर्यत। प्रथमवारं 97-नवदशशततमे वर्षे आचर्यमाणः अयं दिवसः 69-नवदशशततमे वर्षे यूनेस्को सम्मेलने प्रस्तावितः। अयं दिवसः पृथिव्याः संरक्षणस्य आवश्यकतायाः विषये जनानाम् अवधानम् आकर्षयति। उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः नागरिकान् अस्य ग्रहस्य रक्षणार्थं स्वस्य प्रतिबद्धतां उद्घाटयितुं प्रार्थितवान्। प्रधानमन्त्री नरेन्द्र मोदिना उक्तं यत् मानवस्य कल्याणं भूमेः संरक्षणे अवलम्बते। अस्मिन् अवसरे आकाशवाणी वार्ता सेवा प्रभागस्य महानिर्देशकः धीरज एम काकडिया नवदेहल्याम् आकाशवाणी भवने अधिकारिभ्यः कर्मचारिभ्यः च पर्यावरण संरक्षणाय प्रतिज्ञां कारितवान् इति वार्ताः। धन्यवादाः।